ఈ పీజీ పాఠశాలాयै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीय संस्कृत संस्थानस्य राजीव गांधी परिसरे व्याकरण विभागे आचार्यः अस्मि। मम नाम CS षण्मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे तल्युट् तुमुन् कलर्थेषु वासरूपविधिर्नास्ति, लादेशेषु वासरूपविधिर्नास्ति, उभयनिर्देशे पंचमी निर्देशो बलीयान् इति तिस्रः परिभाषाः अधिकृत्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। हसितं हसनम् इत्यत्र अनुपपत्ति प्रदर्शनम्, इच्छति भोक्तुम् इत्यत्र अनुपपत्ति प्रदर्शनम्, ईषत्पानः सोमो भवता इत्यत्र अनुपपत्ति प्रदर्शनम्, श्वः पक्ता इत्यत्र अनुपपत्ति प्रदर्शनम्, ङमोह्रस्वादिचि ङमुन्नित्यम् इति सूत्रार्थ विषये अनुपपत्ति प्रदर्शनम् इत्येवमाद्याः विचाराः अद्य विशेषतया प्रस्तूयन्ते। पूर्वस्मिन् पाठे वासरूपो स्त्रियाम् इति परिभाषायाः विषये चर्चा कृता। तत्र ताच्छीलिकेषु वासरूपविधिर्नास्ति इत्यपि निरूपणं कृतम्। एवं वासरूपो स्त्रियाम् इति परिभाषा केवलं ताच्छीलिकेष्वेव न प्रवर्तते इति स्वीकारे अन्यत्र दोषाः प्राप्नुवन्ति। तान् दोषान् इदानीम् अस्यां परिभाषायां वयं विचारयामः। प्रथमतः हसितं हसनम् इति द्वयोः रूपयोः निष्पत्तिः कथम् इति किञ्चित् परिशीलयामः। हस हसने इति धातोः नपुंसके भावेक्तः इत्यनेन भावेक्त प्रत्ययः विहितः। हस त तप्रत्ययस्य आर्धातकत्वेन आर्थधातुकस्येड्वलादेः इत्यनेन इडागमे सति हसिता इति भवति। अस्य कृदन्तत्वेन कृतध्यसमासाश्च इत्यनेन प्राद्वयसंज्ञायां सुप्रत्ययः। भावक्तान्तं नपुंसके भवति इति कथनात् अत्र नपुंसके सोः अमादेशे अमिपूर्वः इत्यनेन पूर्वरूपे हसितम् इति रूपं भवति। हसितम् इत्यस्य छात्रस्य इति योगे कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठी छात्रस्य हसितम् इति रूपं भवति। एवमेव हसधातोः ल्युटि च इत्यनेन नपुंसके भावे ल्युट् प्रत्ययः विहितः। ल्युट् प्रत्यये टकारस्य इत्संज्ञा लकारस्यापि इत्संज्ञा यु इति तिष्ठति। यु इत्यस्य युवोरनाकौ इत्यनेन अनादेशे सति हस अन हसन इत्यस्य इदानीं कृदन्तत्वेन प्राद्वयसंज्ञायां नपुंसकत्वविवक्षायां सुप्रत्यये तस्य अमादेशे सति अमिपूर्वः इत्यनेन पूर्वरूपे हसनम् इति रूपं भवति। अस्यापि हसनम् इति कृदन्तयोगे छात्रस्य हसनम् इति कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठी छात्रस्य हसितं छात्रस्य
हसनम इति द्वयोः प्रयोगयोः उपपत्तिः अस्ति। एतौ द्वौ प्रत्ययौ भावे इति सूत्र विहित घञ् प्रत्ययस्य अपवादौ। भावे इति सूत्रेण सिद्धावस्थापन्नो धात्वर्थो भावः तत्र घञ् स्यात् इत्यनेन घञ् प्रत्ययः विहितः। अयञ्च घञ् प्रत्ययः उत्सर्गः भवति। एतौ द्वौ प्रत्ययौ अपवादौ भवतः। अतः वासरूपो स्त्रियाम् इत्यनेन असरूपः अपवाद प्रत्ययः असरूपौ एतौ अपवाद प्रत्ययौ उत्सर्गस्य घयः विकल्पेन बाधकत्वे सति। इदानीं हस धातोः घञ् प्रत्यये हस आ घयः इत्वात् अतोपधायाः इत्यनेन उपधावृद्धौ हास इति भवति। तस्मात् सुप्रत्यये घञ्जपाः पुंसि इति कथनात् पुल्लिङ्गे सुप्रत्यये सस्य ऋत्वे विसर्गे हासः इति रूपं भवति। छात्रस्य हासः इति रूपमपि इदानीं स्यात्। यथा छात्रस्य हसितं छात्रस्य हसनम् इति द्वयोः प्रयोगयोः साधुत्वम् उक्तं, तद्वत् छात्रस्य हासः इति घयन्तयोगे अत्रापि कर्मणि कर्तृकर्मणोः कृते इत्यनेन षष्ट्यां छात्रस्य हासः इति रूपमपि प्राप्नोति इति एकः दोषः। एवमेव इच्छति भोक्तुम् इत्यत्र समानकर्तृकेषु तुमुन् इत्यनेन इच्छार्थेषु एककर्तृकेषु उपपदेषु धातोः तुमुन् प्रत्ययः विहितः। अत्र इच्छति भोक्तुम् इत्यत्र भुज धातोः तुमुन् प्रत्ययः। तुमुन् प्रत्यये भुज तुम् इति स्थिते तुमुनः आर्धधातुकत्वेन पुगन्तलघूपदस्य च इत्यनेन पुगन्तस्य लघूपदस्य च अङ्गस्य इकः गुणः स्यात् सार्वधातुकार्धातुकयोः इत्यनेन लघूपदगुणः भवति। चोः कुः इत्यनेन कुत्वे सति भोक्तुम् इति। भोक्तुमिति मान्तम् अस्ति कृदन्तमस्ति, अतः कृन्मेजन्तः इत्यनेन अस्य अव्ययसंज्ञा भवति। अव्ययसंज्ञायां पूर्वं प्रातिपदिकसंज्ञायाम् उत्पन्नस्य शोः अव्ययादाप् सुपः इत्यनेन लुक् भवति। लुकि सति भोक्तुम् इति रूपं भवति। इच्छति भोक्तुम् इति। इच्छार्थेषु लिङ्लोटौ इत्यनेन इच्छार्थेषु लिङ्लोटौ विहितौ। इच्छामि भुञ्जीता इति लिङ् भुजधातोः लिङ् विधिलिङ्गि भुञ्जीता इति रूपं भवति। इच्छामि भुङ्क्ताम् इति लोट्। इच्छामि भुञ्जीत भवान् इच्छामि भुङ्क्तां भवान् इति वाक्यानि भवन्ति। अत्र इच्छार्थेषु विहितः समानकर्तृकेषु तुमुन् इति सूत्रविहितः तुमुन् अपवादः अस्ति। लिङ्लोटौ उत्सर्गौ स्तः। अत्र उत्सर्गापवादयोः असारूप्यमस्ति। यतोहि उत्सर्गः अस्ति लिङ् लोट्, अपवादः अस्ति तुमुन्। असारूप्यमस्ति। असारूप्यात् वासरूपो स्त्रियाम् इत्यनेन विकल्पेन बाधकत्वे लिङ्लोटावपि प्राप्नुतः। तुमुनः पर्यायत्वेन लिङ्लोटावपि प्राप्नुतः। अतः इच्छति भोक्तुम् इतिवतु इच्छति भुञ्जीता इच्छति भुङ्क्ताम्
इति अपि प्रयोगयोः आपत्तिः अस्ति इति अपरः दोषः। तृतीयः दोषः अपि अस्ति। ईषत्पानः सोमो भवता इत्यत्र इच्छार्थेषु उपपदेषु पाधातोः आतो युचु इत्यनेन आदन्ताद्धातोः युच् प्रत्ययः भवति इति युज् विहितः। युच् प्रत्यये युकारः शिष्यते, तस्य पाधातोः इदानीं युच् प्रत्यये पा यु युवोर्णाकौ इत्यनेन अनादेशे पानः इति रूपं भवति। अयञ्च युच् प्रत्ययः ईषद्दुस्सुषु कृच्छ्रा कृच्छ्रार्थेषु खल् इति विहित खल् प्रत्ययस्य अपवादः। खल् उत्सर्गः अस्ति, युच् अपवादः अस्ति। अनयोः उभयोः असारूप्यम् अस्ति। अतः विकल्पेन बाधकत्वे यदा युच् प्रत्यये सति पानः इति रूपं जातम्, अतः युच् विकल्पेन बाधकत्वे खल् प्रत्ययेपि खल् प्रत्ययोपि तत्र स्यात्। तथा चेत् अनिष्टं रूपं भवति इति तृतीयः दोषः अत्र इदानीम् अस्ति। एवं रीत्या त्रिषु स्थलेषु दोषः वासरूपो स्त्रियाम् इत्यस्य स्वीकारे अस्ति। एतेषां दोषाणां वारणार्थम् एषा परिभाषा आरब्धा। तल्युट् तुमुन् कलर्धेषु वासरूप विधिर्नास्ति इति। ता ल्युट् तुमुन् कलर्धेषु, तश्च ल्युट् च तुमुन् च कलर्थश्च तल्युट् तुमुन् कलर्थाः तेषु असरूपः अपवादः उत्सर्गं विकल्पेन न बाधते। विकल्पेन न बाधते इति कथनेन नित्यमेव बाधते इति अत्र परिभाषया बोध्यते। प्रकृते अत्र नपुंसके भावेक्तः इति क्तप्रत्ययः, ल्युट् च इति ल्युट् प्रत्ययः। एतयोः विषये वासरूपविधिः नास्ति इति कथनात् घयः नित्यम् एतौ द्वौ प्रत्ययौ बाधकौ भवतः। तदनन्तरं तुमुन्, इच्छार्थेषु तुमुन् इति विहित तुमुन् लोटयोः नित्यं बाधकः भवति। तदनन्तरं कलर्थकः यः युच् प्रत्ययः अस्ति, स च युच् प्रत्ययः खल् प्रत्ययस्य नित्यं बाधकः भवति। अतः पूर्वोक्ताः दोषाः परिहृताः भवन्ति। कल्युट् तल्युट् तुमुन् कलर्धेषु वासरूपविधिर्नास्ति इति परिभाषायाः स्वीकारात्। अस्याः परिभाषायाः ज्ञापकमस्ति। ज्ञापकम् इति कथनापेक्षया वासरूपो स्त्रियाम् इत्यस्य अनित्यत्वं स्वीक्रियते चेत् तदानीम् एषा परिभाषा वासरूपो स्त्रियाम् इति परिभाषा न प्रवर्तते इति कथयामश्चेत् तदानीं तत्र वासरूपविधिः नास्ति इति प्रतीयते एव खलु। तथापि किञ्चित् ज्ञापकत्वरूपेण अत्र सूददीपदीक्षश्च इति सूत्रेण दीपेः युज्निषेधेन अनित्या एषा अनित्या वासरूपविधिः इति ज्ञायते। क्व अनित्या? तर्हि इदानीं वासरूपविधिः अनित्या इति कथयामश्चेत् तर्हि सर्वत्रापि वासरूपविधिः न भवत्येव खलु इति न भवत्येव इति न मन्तव्यम्। क्व अनित्या इति चेत् एतेषु प्रत्ययेषु इति अनया परिभाषया भोज्यते। तल्युट् तुमुन् कलर्थविषये एव वासरूपविधिः अनित्या, नाम एतेषु स्थलेषु अपवादः उत्सर्गं नित्यं बाधते इति। अतः तदनित्यत्वमूलिका इयम् इति नागेशस्य आशयः। अर्हे कृत्यदृचश्च
इति सूत्रस्थं कृत्यतृज्ग्रहणं वासरूपोस्त्रियाम् इत्यस्य अनित्यत्वं ज्ञापयति। विशिष्य तन्मूलिका एषा इति। तत्र हि विचारः एवं करणीयः। तयोरेव कृत्यक्तकलर्थाः इत्यनेन कृत्य कृत कलर्थाः भावे कर्मणि च विहिताः। अतः ते प्रत्ययाः उत्सर्गाः भवन्ति। कृत्यप्रत्ययाः क्तप्रत्ययाः खलर्थाश्च उत्सर्गाः भवन्ति। अर्हे कृत्यतृचश्च इति सूत्रे लिङ् यदि इति सूत्रात् लिङ् इत्यनेन वर्तते। अर्हः नाम योग्यः इत्यर्थः। योग्ये कर्तरि गम्ये कृत्याः तृच् लिङ् च भवन्ति इति सूत्रार्थः। योग्ये कर्तरि गम्ये कृत्याः तृच् लिङ् च भवन्ति इति सूत्रार्थः अस्ति। उदाहरणम् अस्ति त्वं कन्यां वहेः। त्वं कन्यां वहेः वोढुं शक्तः इत्यर्थः। विशिष्य अर्हार्धे विधानात् कृत्यप्रत्ययाः तृच् लिङ् च अपवादाः भवन्ति। विशिष्य अर्हार्थे विधानात् कृत्यप्रत्ययाः तृच् प्रत्ययः लिङ् च अपवादाः भवन्ति। अपवादेषु लिङप्यस्ति। स च कृत्यतृचोः असरूपः अस्ति। अतः वासरूपो स्त्रियाम् इत्यनेन विकल्पेन बाधादेव कृत्यतृचौ भवतः। अतः कृत्यतृचोः पुनः विधानं व्यर्थम्। तद्व्यर्थीभूय वासरूपविधेः अनित्यत्वं ज्ञापयति। तस्य अनित्यत्वमेव अस्याः परिभाषायाः स्वरूपं तल्युट् कलर्थेषु वासरूपविधिर्नास्ति इति। तेन असरूपत्वेपि नित्यबाधकत्वात् तयोः कृत्यतृचोः उत्पत्त्यर्थं कृत्यतृज्ग्रहणं स्वांसे चरितार्थम्। ताच्छीलिकेषु वासरूपविधिर्नास्ति इत्युक्तम्। तल्युट् कलर्थेषु वासरूपविधिर्नास्ति इति स्थलद्वये एव वासरूपविधिः नास्ति इति निर्णये अन्यत्र दोषः प्राप्नोति इति मत्वा इदानीं परिभाषान्तरम् आरभ्यते परिभाषेन्दुशेखरकारेण। श्वः पक्ता। अत्र पक्ता इति पचधातोः लुट्लकारे रूपम्। पचधातोः लुट्लकारे प्रथमपुरुष एकवचने तिप्रत्यये पच ति इति स्थिते स्यतासील् लुटोः इत्यनेन लुट्लकारे तास् प्रत्यये पच तास् अनन्तरं लुटः स्थाने तिप्रत्यये पच तास् ति इति स्थिते लुटः प्रथमस्य डारौ रसः इत्यनेन डा आदेशे डकारस्य इत्संज्ञायाम् आ इति भवति। पच तास् आ डित्वात् टिलोपे तास् इत्यत्र विद्यमान आस् इत्यस्य लोपे पच तु आ पच ता ककारस्य चोक्कुः इत्यनेन कुत्वे पक्ता इति रूपं भवति। पक्ता पक्तारो पक्तारः इति। अत्र यः लुट्लकारः अस्ति अयञ्च लुट्लकारः अनद्यतन भविष्यति विहितः। भविष्यत् सामान्ये लुट्लकारः विहितः, लृट्लकारः विहितः। अतः लृट्लकारः उत्सर्गः भवति। अनद्यतन भविष्यति विहितः लुट्लकारः अपवादः भवति। यद्यपि उभयत्रापि लकार एव अस्ति,
तयोः तिङादेशापि स्वरूपा एव तेषाम् आदेशेषु असारूप्यमस्ति। यथा लुट्स्थानिकः तिप्रत्ययः तिप्रत्ययस्य डादेशः प्रवर्तते, लृट्स्थानिकस्य तिप्रत्ययः तिप्रत्यये एव आदेशः। एवम् उभयोः असरूपत्वात् वासरूपो स्त्रियाम् इच्छनेन विकल्पेन बाधकत्वे श्वः पक्ता इतिवत् श्वः पक्ष्यति इत्यपि स्यात् इति शङ्कायाम् एषा परिभाषा आरब्धा लादेशेषु वासरूपविधिर्नास्ति इति। लादेशेषु वासरूपविधिः नास्ति इति। परिभाषायाम् आदेशपदं स्वप्रवृत्त्युत्तरकालिकवैरूप्यवति लाक्षणिकम् इति ग्रन्थकारस्य अभिप्रायः। तस्य आदेशपदस्य लः इत्यनेन कर्मधारयः, आदेशश्चासौ लश्च लादेशः इति कडाराः कर्मधारये इत्यत्र कडारादिगणे लस्य पाठात् पूर्वनिपातः। तथा च आदेशप्रवृत्त्युत्तरकालिकवैरूप्यवत्सु लकारेषु वासरूपविधिः नास्ति इति परिभाषायाः अर्थः लभ्यते। श्वः पक्ता इत्यत्र समन्वयं कुर्मः। आदेशः अस्ति तिवादेशः, तत् प्रवृत्त्युत्तरकालिकं यद्वैरूप्यं डारूपं, लृट्लकारे तु आदेशः तिबादेशः, तत्प्रवृत्त्युत्तरकालिकवैरूप्यं नास्ति। अतः अत्र वासरूपविधिः न प्रवर्तते। अपवादः उत्सर्गं नित्यं बाधते, अतः अनद्यतन भविष्यति न लृट् लकार प्रयोगः। अस्याः परिभाषायाः ज्ञापकं किम् इति किञ्चित् वयं परिशीलयामश्चेत् ज्ञापकं विद्यते। हशश्वतोर्लङ्च इति सूत्रस्थं लङ्ग्रहणं। ह शश्वतोः उपपदयोः लिङ् विषये लङ् स्यात्, चात् लिट् इति सूत्रार्थः। इति ह अकरोत्, इति ह चकार इति। शश्वत् अकरोत्, शश्वत् चकारवा इति। अनद्यतने लङ् इति सूत्रेण अनद्यतने भूते अर्थे लङ् विहितः। अयम् उत्सर्गः अस्ति। परोक्षे लिट् इति सूत्रेण परोक्ष अनद्यतनभूते अर्थे लिट् विहितः। अतः विशिष्य विधानात् अयम् अपवादः। लङ्लिटोः उभयोः प्रयोगे असारूप्यं वर्तते। भूधातोः लङि अभवत् इति भवति, लिटि बभूव इति भवति। प्रयोगे असारूप्यं निमित्तीकृत्य वासरूपो स्त्रियाम् इच्छनेन विकल्पेन बाधकत्वे लिड्विषये लङः अपि सिद्धौ सूत्रे लङ्ग्रहणं व्यर्थम्। तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति। लादेशेषु वासरूपविधिः नास्ति इति। ज्ञापितायां तु लादेशेषु वासरूपविधेः अभावात् लिड्विषये लङः प्राप्तेरेव अभावेन तद्विधानार्थं लङ्ग्रहणं स्वांसे चरितार्थं भवति। अयम् एकः विशिष्टः अंशः अत्र इदानीम् उच्यते। आदेशकृतवैरूप्यवत्सु एषा परिभाषा न प्रवर्तते इति इदानीं निरूप्यते। लटः स्थाने एव तिबादयः विहिताः। लटः स्थाने एव
लटशत्रुशानचाव प्रथमा समानाधिकरणे इचनेन शत्रुशानचौ विहितौ। सामान्यतः लस्य इचनेन लकारस्य स्थाने तिवादीनां विधानेन तिवादयः उत्सर्गाः भवन्ति। विशिष्य लटः स्थाने शत्रुशानचोः विधानात् एतौ अपवादौ भवतः। उभयत्रापि स्थाने लकार एव, अतः उत्सर्गापवादयोः असारूप्यात् वासरूपो स्त्रियाम् इच्छनेनैव विकल्पे सिद्धे शत्रुविधायके सूत्रे लटस्य शत्रुशानचाव प्रथमा समानाधिकरणे इत्यत्र नन्वोर्विभाषा इति सूत्रात् विभाषाग्रहणस्य अनुवृत्तिं स्वीकृत्य विकल्पेन शत्रुशानचौ भवतः इत्युच्यते। इदानीं विभाषाग्रहणानुवृत्तेः आवश्यकता नास्ति। वासरूपो स्त्रियाम् इच्छनेनैव विकल्पे सिद्धे तद्व्यर्थीभूय ज्ञापयति आदेशकृतवैरूप्यवत्सु वासरूपविधिः न प्रवर्तते इति। तेन नित्ये बाधकत्वे प्राप्ते विकल्पेन बाधनार्थं विभाषानुवृत्तिः स्वांसे चरितार्था भवति। तेन अप्रथमा सामानाधिकरण्ये तिङन्तप्रयोगः न भवति। अतः पचति चैत्रं पश्य इति प्रयोगः साधुर्न भवति। इतः परं तृतीया परिभाषा अस्ति उभयनिर्देशे पंचमी निर्देशो बलीयान् इति परिभाषा। तस्याः परिभाषायाः का आवश्यकता, कः अर्थः इत्यादीन् विचारान् वयमिदानीं परिशीलयामः। ङमो ह्रस्वात् च ङमुन्नित्यम् इति सूत्रं विद्यते। अनेन सूत्रेण ङमुडागमः विधीयते। ह्रस्वात् परो यो ङम् तदन्तं यत्पदं तस्मात् परस्य अचः नित्यं ङम् स्यात् इति सूत्रार्थः सिद्धान्तकौमुद्यां वर्णितः। प्रत्यङ्गात्मा सुगण्णीशः इत्यादीनि उदाहरणान्यपि प्रदर्शितानि। सम्प्रति विचारः कः इति चेत् अस्मिन् सूत्रे ङमः इति पदमस्ति, अचि इति पदमस्ति। ङमः इति पञ्चम्यन्तमस्ति, दिग्योगलक्षणपञ्चमी अस्ति। अतः तस्मादित्युत्तरस्य इति परिभाषया ङमः परस्य इत्यर्थः लभ्यते। ङमः परस्य इति यथा अर्थः वर्ण्यते तदानीम् अचि इति सप्तम्यन्तस्य षष्ट्यन्तत्वं प्रकल्प्य ङमः परस्य अचः ङमुड्भवति इत्यर्थः वर्णनीयः। अस्मिन्नेव सूत्रे अचि इति सप्तम्यन्तं पदमस्ति। अचि इति सप्तम्यन्तस्य सत्वात् औपश्लेषिकाधिकरणसप्तमी यत्र भवति तत्र वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम् इति तस्मिन् निर्दिष्टे पूर्वस्य इति सूत्रस्य प्रवृत्तिः भवति। तदानीं सूत्रार्थः एवं भवति ङमः इति पंचमी न इदानीं ङमः इति षष्ठी भवति। तदानीं ङमः अचिपरे ङमुड् भवति इति सूत्रार्थः भवेत्। ङमः परस्य अचः इति वा अचिपरे ङमः ङमुट् इति सूत्रार्थः वर्णनीयो वा। यतः पंचमी निर्देशोऽपि अस्ति, सप्तमी निर्देशोऽपि अस्ति। अतः पंचमी निर्देशसत्वात् तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थितिः, अचीति सप्तमी निर्देशस्य सत्वात् तस्मिन् निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थितिः कल्पनीया। तथा चेत् सूत्रार्थः एवं वर्णनीयो वा तथा वर्णनीयो वा इति संशये सति। तदानीम् एषा परिभाषा आरब्धा। उभयनिर्देशे पंचमी निर्देशो बलीयान् इति। उभयोः निर्देशः उभयनिर्देशः तस्मिन् उभयनिर्देशे यत्र सप्तमी निर्देशः भवति पंचमी निर्देशः भवति तादृशेषु स्थलेषु पंचमी निर्देशः बलीयान् भवति। प्रकृते ङमोरस्वाजिगमुन्नित्यम् इति सूत्रे पंचमी निर्देशस्य प्राबल्यस्वीकारात्
अत्र अचीति सप्तमी निर्देशः अस्ति चेदपि तस्मिन् निर्दिष्टे पूर्वस्य इति परिभाषायाः प्रवृत्तिः न भवति। अचीति सप्तमी षष्ठी रूपेण विपरिणामं प्राप्य गमः परस्य अचः ngमुद्भवति इत्यर्थं बोधयति इति। इदानीं यत्र सप्तमी पंचमी इति उभयोः निर्देशः भवति तादृशेषु स्थलेषु पंचमी निर्देशः बलीयान् इति पंचमी निर्देशस्य बलवत्वम् उच्यते। वस्तुतः सूत्रक्रमेपि तस्मिन् निर्दिष्टे पूर्वस्य इति सूत्र अनन्तरमेव तस्मादित्युत्तरस्य इति सूत्रमप्यस्ति। अतः सर्वात्मना इदानीं पंचमी निर्देशस्यैव प्राबल्यं वा सर्वत्र इति चेत् तत्र काचित् व्यवस्थां ग्रन्थकारः अस्माकं कृते प्रदर्शयति। यत्र सप्तमी निर्देशः चरितार्थः तादृशेषु स्थलेषु पंचमी निर्देशः न चरितार्थः, अतः पंचमी निर्देशस्य तत्र बलवत्वं वक्तव्यम्। प्रकृते ngमोह्रस्वादिगमुन्नित्यम् इति सूत्रे अचीति सप्तमी निर्देशस्य मयमुयो वो वा इति सूत्रे चारितार्थ्यमस्ति। मयः परस्य वुयः वो वा स्यात् अचि परे इत्युच्यते। अतः तत्र सप्तमी निर्देशः चरितार्थः, पंचमी निर्देशः ngमः इति अनवकाशः अस्ति। अतः अनवकाशत्वात् पंचमी निर्देशस्य प्राबल्यम्। अनेन किं ज्ञायते इति चेत् यत्र अनवकाशत्वं पंचमी निर्देशस्य तादृशेषु स्थलेषु पंचमी निर्देशस्य बलवत्वम् इति। इदानीं डस्सिधुटु इति सूत्रमस्ति। तत्र डः इति पंचमी अस्ति, सि इति सप्तमी अस्ति। इदानीम् अत्र पंचमी निर्देशस्य प्राबल्यं वक्तव्यं वा, सि इति सप्तमी निर्देशस्य प्राबल्यं वक्तव्यं वा इति चेत् डः इति पंचम्यापि कुत्रापि चारितार्थ्यं नास्ति, सि इति सप्तम्यापि कुत्रापि चारितार्थ्यं नास्ति। उभयोः अचारितार्थे पंचमी निर्देशः परत्वात् बलीयान्। तदानीं विप्रतिषेधे परं कार्यम् इति उभयोः अन्यत्र चारितार्थे परस्य बलवत्वम्, उभयोरपि अन्यत्र अचारितार्थेपि परस्य प्राबल्यम् इति उभयोः समत्वमस्ति। अतः पंचमी निर्देशस्य बलीयत्वम् अचारितार्थेन उभयोरपि अचारितार्थे परत्वात् पंचमी निर्देशः बलीयान् इति निर्णीयते। इदानीम् आमि सर्वनाम्नः सुटु इत्यत्र परिशीलयामश्चेत् तत्र आमि सर्वनाम्नः सुटु अदन्तात् परस्य सर्वनाम्नः विहितस्य आमः सुडागमः स्यात् इति सूत्रार्थः वर्ण्यते। सर्वेषाम् इति प्रसिद्धम् उदाहरणमपि प्रदर्श्यते। तत्र आत् इति पंचमी अस्ति, आमि इति सप्तमी अस्ति। इदानीं कस्य निर्देशस्य प्राबल्यं वक्तव्यम् इति चेत् अत्र उभयोः चारितार्थ्यमस्ति। आत् इति पंचमी आज्यसे रसुकु इत्यत्र पंचम्याः आदिति पंचम्याः चारितार्थ्यमस्ति। आमीति सप्तम्याः त्रयस्त्रयः इत्यत्र चारितार्थ्यमस्ति। त्रिशब्दस्य त्रयादेशः स्यात् आमि परे इति। एवम् अन्यत्र चरितार्थयोः द्वयोः निर्देशयोः इदानीम् अत्र आमि सर्वनाम्नः सुटु इत्यत्र अस्ति। तदानीं किं कर्तव्यं चेत् उभयोः चारितार्थे पंचमी निर्देशस्य बलीयस्त्वम्। अतः अदन्तात् सर्वनाम्नः परस्य आमः सुडागमः स्यात् इति आमीति सप्तम्याः सस्यर्थत्वं कल्प्यते। बलवत्वं नाम किम्
इति चेत् बलवत्वं नाम स्वार्थ अपरित्यागः। यः बलवान् भवति सः कुत्रचित् उपविशति चेत् तत्रैव इदं मदीयं स्थलम् इति तत्रैव उपविशति। अन्यस्य स्थले उपविश्यापि तदानीम् अन्यः कश्चित् अन्यः अन्येन स्थलान्तरान्वेषणं कर्तव्यं। तद्वत् अत्रापि यस्य निर्देशस्य प्राबल्यं स च निर्देशः स्वीयमर्थं बोधयति, अन्य निर्देशम् अर्थान्तरं प्रति नयति। अयमेव शब्दस्य स्वभावः। अतः अत्र उभयोः चारितार्थे पंचमी निर्देशस्य प्राबल्यस्य उदाहरणम् आमिसर्वनाम्नः सुटु इति। आनेमुकु इति सूत्रमस्ति। आनेमुकु इति सूत्रे सप्तम्याः बलवत्वम्। आनेमुकु अदन्तस्याङ्गस्य मुगागमस्यात् आने परे इति। अत्र इदानीम् आने इति सप्तमी निर्देशः अस्ति, अतः इति पंचमी निर्देशः अस्ति। अतः इति पंचमी निर्देशस्य प्राबल्यं वक्तव्यम् अनया परिभाषया। परम् अत्र आनेमुकु अत्र आने इति सप्तमी निर्देशस्य बलवत्वम् उच्यते। कुतः बलवत्वं तस्य इति चेत् पंचमी निर्देशस्य चारितार्थ्यात्। पंचमी निर्देशः अतोयेयः इत्यत्र चरितार्थः अस्ति। अतः परस्य सार्वधातुकावयवस्य या इत्यस्य ईष्यात् इत्यर्थः तत्र वर्ण्यते। तत्र पंचमी निर्देशस्य चारितार्थ्यमस्ति, सप्तमी निर्देशस्य चारितार्थ्यं नास्ति। अतः तत्र सप्तमी निर्देशस्य बलवत्वं बोध्यते। अतः एतावता किं ज्ञायते इति चेत् यत्र पंचमी निर्देशस्य वा पंचमी निर्देशस्य बलवत्वं वक्तव्यं तादृशेषु स्थलेषु पंचम्याः अनवकाशत्वेन वा अथवा परत्वाद्वा तस्य प्राबल्यं वक्तव्यं। यदि सप्तमी निर्देशोऽपि कदाचित् निरवकाशश्चेत् तस्य कुत्रापि अवकाशः नास्ति चेत् तादृशेषु स्थलेषु सप्तमी निर्देशस्यापि प्राबल्यं वक्तव्यमेव इति ग्रन्थकर्तुः आशयः।